तव विलोकनाद् गोपिकाजनाः प्रमदसङ्कुलाः पङ्कजेक्षणा अमृतधारया सम्प्लुताः इव स्तिमिततां ददुः त्वद् पुरोगताः ददुस्त्वत्पुरोगताः। तव विलोकनाद् गोपिकाजना प्रमदसङ्कुला पङ्कजेक्षणा अमृतधारया सम्प्लुता इव स्तिमिततां ददु त्वत्पुरोगता। तदनु काचन त्वत्कराम्बुजं सपदि गृह्णति निर्विशङ्किता घनपयोधरे सन्निधाय सा पुलकसंवृता तस्तुषी चिरम्। तदनु काचना त्वत्कराम्बुजं सपदि गृह्णति निर्विशङ्किता घनपयोधरे सन्निधाय सा पुलकसंवृता तस्तुषी चिरम्। तव विभो पराकोमलं भुजं निजगलान्तरे पर्यवेष्टयद् गलसमुद्गतं प्राणमारुदं प्रतिनिरुन्धति इव अधिहर्षुला प्रतिनिरुन्धति वादिहर्षुला। तव विभो पराकोमलं भुजं निजगलान्तरे पर्यवेष्टयद् गलसमुद्गतं प्राणमारुदं प्रतिनिरुन्धति वादिहर्षुला। अभगतत्रभा का अभिकामिनी काभिकामिनी तव मुगाम्बुजाद् पूगचर्वितं प्रतिगृह्य तद् वक्त्रपङ्कजे तद्वक्त्रपङ्कजे निददति गदा पूर्णकामदाम्। अभगतत्रभा काभिकामिनी तव मुगाम्बुजात् पूगचर्वितं प्रतिगृह्य तद्वक्त्रपङ्कजे निददति गदा पूर्णकामदाम्। विगरुणः वने संविहाय माम् अभगतः असि का अभगतोऽसि का त्वाम् इह स्पृशेद् इति सरोषया तावदेकया सजललोचनं वीक्षितः भवान्। विगरुणो वने
संविहाय माम् अभगदोऽसि का त्वामिह स्पृशेद् इति सरोषया तावदेकया सजललोचनं वीक्षितो भवान् इति मुदा आगुलैः वल्लवीजनैः मुदागुलैर्वल्लवीजनैः सममुपागतो यामुने तडे मृदुकुज मृदुकुजाम्बरैः कल्पिदासने गुसृणबासुरे पर्यशोभदाः इति मुदागुलैर्वल्लवीजनैः सममुपागतो यामुने तडे मृदुकुजाम्बरैः कल्पिदासने गुसृणबासुरे पर्यशोभदा कदिविधा कृपा के अपि सर्वतः केऽपि सर्वतो धृतदयोदयाः केचिदाश्रिते कदिचिदीदृशा मादृशेषु अभि इति अभिहितः मादृशेष्वभीति अभिहितः भवान् वल्लवीजनैः कदिविधा कृपा केऽपि सर्वतो धृतदयोदया केचिदाश्रिते कदिचिदीदृशा मादृशेष्वभीति अभिहितो भवान् वल्लवीजनैः अयि कुमारिका नैव शङ्क्यतां कठिनता मयि प्रेमकातरे मयि तु चेतसः वह अनुवृत्तये चेतसो वो अनुवृत्तये कृतम् इदं मया इति ऊजिवान् भवान् कृतमिदं मयेत्यूजिवान् भवान् अयि कुमारिका नैव शङ्क्यताम् कठिनता मयि प्रेमकातरे मयि तु चेतसो अनुवृत्तये कृतमिदं मयेत्यूजिवान् भवान् अयि निशम्यतां जीववल्लभा प्रियतमः प्रियतमो जनः न ईदृशः नेदृशो मम तदिह रम्यतां रम्ययामिनीषु अनुपरोधम् इति आलभो विभो अयि निशम्यतां जीववल्लभा प्रियतमो जनो नेदृशो मम तदिह रम्यतां रम्ययामिनीषु अनुपरोधमेत्यालभो विभो इति गिरादिकं मोदं येदुरैः मोदमेदुरैर्व्रजवधूजनैः सागमारमन् कलिदकौतुगो रासगेलने गुरुपुरीपदे पाहि मां गदाद इति गिरादिकं मोदमेधुरैर्व्रजवधूजनैः
व्रजवधूजनैः सागमारमन् कलिदकौतुको रासकेलने गुरुपुरीपदे पाहि मां गदात्।